हाय फ्रेंड्स, संस्कृतशाला में आपका स्वागत है और मैं हूं सोनल मतानी। टुडेज टॉपिक एसे ऑन माय मदर। मम माता। मम मातुः नाम कुन्दनबेनः अस्ति। तस्याः आयुः 34 वर्षाणि अस्ति। सा परिवारे आनन्दं वर्धयति। सा मम परिवारस्य पालनं करोति। सा प्रातःकाले उत्थाय गृहकार्यं करोति। तया विना गृहं शून्यमिव भासते। सा मया सह उद्याने अपि क्रीडति। सा अस्माकं कृते बहु कष्टं करोति। सा अस्माकं प्रथमः गुरुः भवति। तस्यै सङ्गीतश्रवणं रोचते। तस्यै पुस्तकपठनम् अपि रोचते। माता अस्माकं जीवनस्य आधारस्तम्भम् अस्ति। थैंक्स फॉर वॉचिंग।